अत्यदिष्टदशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमान् अतोऽध्यायागस्य पुरुषः पाद्योऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमेवं विद्वानमृतैः भवतिरान्यः पन्थः तस्य धीराः पर्याणीयन्ति योनिं मरीचिनां पदमञ्चति वेदुषः यो देवेभ्यो दमति यो देवानां पुरोहितः पूर्वै देवेभ्यो जातः स्वामी देवताभ्यो नमः। ओम मंगलपुरुषेन्द्राय मणियगुणात्मने चक्रवर्तिसुताय आत्मरूपाय मंगलम्। ओम श्री सत्याञ्जनेय स्वामी देवताभ्यो नमः। श्री अष्टलक्ष्मी समेताः लक्ष्मीनारायण स्वामी देवताभ्यो नमः। श्री देवता समेता सुब्रह्मण्येश्वर स्वामी ओम श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमः। आत्मिकः श्री महालक्ष्मी देवताभ्यो नमः। आनंदमंगल नीराजनं संदर्शयामि नीराजनान्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि। जय श्रीभद्रमारमण गोविंद हरि ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద। श्री प्रपत्ति आंजनेय स्वामी वारिकी जय। आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्।